ननु सा यजति नित्यं हृत्सरोजासनस्थं नतो सकृदिति पुष्पैरष्टभिर्वावपुष्पैः कृतपरमसपर्प्याः सान्द्रा सच्चन्दनाभाः परमलितभुजोरो मण्डलांसो मनीषी स्मितरुचिरमुखेन्दु स्निग्धकौशेयवासाः सुमनिसुरनराणां चक्षुषामुत्सवो भवतु। परमतपरमान्नं प्राप्तमेव प्रयासं प्रभुरिव बभुजेसो वेदवादप्रवीणाः अजितपरमभक्त्या सन्ततं मन्यमानाः सकलजगदधीशः प्रीयतां शौरिरिक्तम् साचरपरिकृप्ते सूक्ष्मवस्त्राते सावती ते साववितनुरूहरूपौ क्षीरवर्गे निषण्णः अरमयदिह नानाकृत्यविद्याविलासै कविजनपरिपारं मण्डयन् मण्टपाग्रम् अवसरमधिगम्य भू विजृम्भादभीष्टो मुखसततगलक्ष्मीभूतपाणिप्रबालाः स्मितनयनविकासैस्तस्य विज्ञातभावः ष्टवसि किमसि कार्यं मन्त्रयामास मङ्क्षुः प्रणतिपरमकृत्या सन्मतेर्यजनौगाः विभभुरणतिदूरे सम्मतास्तानतीत्य अहमः मिकयाशु प्राप्य पार्श्वं प्रणेमुर्भव इह गृहस्था पूर्वसेवां विधातुम्।